ओम श्री गुरुभ्यो नमः। हरिः ओम। अथ श्री लक्ष्मी नरसिंह अष्टोत्तरशतनामावलिः। श्रीमत्पयोनिधि निकेतन चक्रपाणे भोगीन्द्र भोगमणिराजित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोता लक्ष्मी नृसिंह मम देहि करावलम्बम्। ओम नारसिंहाय नमः। ओम महासिंहाय नमः। ओम दिव्यसिंहाय नमः। ओम महाबलाय नमः। ओम उग्रसिंहाय नमः। ओम महादेवाय नमः। ओम स्तंभजाय नमः। ओम उग्रलोचनाय नमः। ओम रौद्राय नमः। ओम सर्वाद्भुताय नमः। ओम श्रीमात्रे नमः। ओम योगनंदाय नमः। ओम त्रिविक्रमाय नमः। ओम हरये नमः। ओम कोलाहलाय नमः। ओम चक्रिणे नमः। ओम विजयिने नमः। ओम जयवर्धनाय नमः। ओम पंचासनाय नमः। ओम परब्रह्माय नमः। ओम अघोराय नमः। ओम घोरविक्रमाय नमः। ओम ज्वलन्मुखाय नमः। ओम ज्वालामालिने नमः। ओम महाज्वालाय नमः। ओम महाप्रभवे नमः। ओम निटलाक्षाय नमः। ओम सहस्राक्षाय नमः। ओम दुर्निरीक्षाय नमः। ओम प्रतापनाय नमः। ओम महादंष्ट्रायुधाय नमः। ओम प्रज्ञाय नमः। ओम चण्डकोपाय नमः। ओम हिरण्यकशिपुध्वंसिने नमः। ओम दैत्यदानभञ्जनाय नमः। ओम गुणभद्राय नमः। ओम महाभद्राय नमः। ओम बलभद्राय नमः। ओम सुभद्राय नमः। ओम कराळाय नमः। ओम विकरणाय नमः। ओम विकर्त्रे नमः। ओम सर्वक्रतुकाय नमः। ओम शुञ्चुमाराय नमः। ओम त्रिलोकात्मने नमः। ओम ईशाय नमः। ओम सर्वेश्वराय नमः। ओम विभवे नमः। ओम भैरवाडम्बराय नमः। ओम दिव्याय नमः। ओम अच्युताय नमः। ओम कविमाधवाय नमः। ओम अधोक्षदाय नमः। ओम अक्षराय नमः। ओम शर्वाय नमः। ओम वनमालिने नमः। ओम वरप्रदाय नमः। ओम विश्वंभराय नमः। ओम अद्भुताय नमः। ओम भव्याय नमः। ओम श्रीविष्णवे नमः। ओम पुरुषोत्तमाय नमः। ओम अनघास्त्राय नमः। ओम नखास्त्राय नमः। ओम सूर्यज्योतिषे नमः। ओम सुरेश्वराय नमः। ओम सहस्रबाहवे नमः। ओम सर्वज्ञाय नमः। ओम सर्वसिद्धिप्रदायकाय नमः। ओम वज्रदंष्ट्राय नमः। ओम वज्रनखाय नमः। ओम महानंदाय नमः। ओम परन्तपाय नमः। ओम सर्वमन्त्रैकरूपाय नमः। ओम सर्वमन्त्रविदारणाय नमः। ओम सर्वतन्त्रात्मकाय नमः। ओम अव्यक्ताय नमः। ओम सुव्यक्ताय नमः। ओम भक्तवत्सलाय नमः। ओम वैशाखशुक्लभूतोत्थाय नमः। ओम शरणागतवत्सलाय नमः। ओम उदारकीर्तये नमः। ओम पुण्यात्मने नमः। ओम महात्मने नमः। ओम चण्डविक्रमाय नमः। ओम वेदत्रयप्रपूज्याय नमः। ओम भगवते नमः। ओम परमेश्वराय नमः। ओम श्रीवत्साङ्काय नमः। ओम श्रीनिवासाय नमः। ओम जगद्व्यापिने नमः। ओम जगन्मायाय नमः। ओम जगत्पालाय नमः। ओम जगन्नाथाय नमः। ओम महाकायाय नमः। ओम द्विरूपभृते नमः। ओम परमात्मने नमः। ओम परञ्ज्योतिषे नमः। ओम निर्गुणाय नमः। ओम नृकेसरिणे नमः। ओम परतत्त्वाय नमः। ओम परन्धामाय नमः। ओम सच्चिदानन्दविग्रहाय नमः। ओम लक्ष्मी नृसिंहाय नमः। ओम सर्वात्मने नमः। ओम धीराय नमः। ओम प्रह्लादपालकाय नमः। इति श्रीलक्ष्मी नृसिंह अष्टोत्तरशतनामावलिः समाप्तः। हरिः ओम।